जय श्रीराम। ऋषभो दक्षिणात्तूर्णं, ऋषभो दक्षिणात्तूर्णं समुद्राजलमाहरत्, समुद्राजलमाहरत् रक्तचन्दनशाखाभिः, रक्तचन्दनशाखाभिः संवृतं काञ्चनं घटं, संवृतं काञ्चनं घटं। ऋषभो दक्षिणात्तूर्णं समुद्राजलमाहरत्, ऋषभो दक्षिणात्तूर्णं समुद्राजलमाहरत् रक्तचन्दनशाखाभिः संवृतं काञ्चनं घटं, रक्तचन्दनशाखाभिः संवृतं काञ्चनं घटं। ऋषभो दक्षिणात्तूर्णं समुद्राज्जलमाहरत् रक्तचन्दनशाखाभिः संवृतं काञ्चनं घटम्। गवयः पश्चिमात्तोया, गवयः पश्चिमात्तोया माजहारमहार्णवात्, माजहारमहार्णवात् रत्नकुम्भेन महता, रत्नकुम्भेन महता शीतं मारुतविक्रमः, शीतं मारुतविक्रमः। गवयः पश्चिमात्तोया माजहारमहार्णवात्, गवयः पश्चिमात्तोया माजहारमहार्णवात् रत्नकुम्भेन महता शीतं मारुतविक्रमः, रत्नकुम्भेन महता शीतं मारुतविक्रमः। गवयः पश्चिमात्तोया माजहारमहार्णवात् रत्नकुम्भेन महता शीतं मारुतविक्रमः। उत्तराश्च जलं शीघ्रम्, उत्तराश्च जलं शीघ्रं गरुडा अनिलविक्रमः, गरुडा अनिलविक्रमः। आजहारा स धर्मात्मा, आजहारा स धर्मात्मा नलः सर्वगुणान्वितः, नलः सर्वगुणान्वितः। उत्तराश्च जलं शीघ्रं गरुडा अनिलविक्रमः, उत्तराश्च जलं शीघ्रं गरुडा अनिलविक्रमः। आजहारा स धर्मात्मा नलः सर्वगुणान्वितः, आजहारा स धर्मात्मा नलः सर्वगुणान्वितः। उत्तराश्च जलं शीघ्रं गरुडा अनिलविक्रमः, आजहारा स धर्मात्मा नलः सर्वगुणान्वितः। ततस्तैर्वानरश्रेष्ठैरानीतं, ततस्तैर्वानरश्रेष्ठैरानीतं प्रेक्षतज्जलं, प्रेक्षतज्जलम् अभिषेकाय रामस्य, अभिषेकाय रामस्य शत्रुघ्नः सचिवैः सह, शत्रुघ्नः सचिवैः सह। पुरोहिताय श्रेष्ठाय, पुरोहिताय श्रेष्ठाय सुहृद्भ्यश्चान्यवेदयत्, सुहृद्भ्यश्चान्यवेदयत्। ततस्तैर्वानरश्रेष्ठैरानीतं प्रेक्षतज्जलं, ततस्तैर्वानरश्रेष्ठैरानीतं प्रेक्षतज्जलम् अभिषेकाय रामस्य शत्रुघ्नः सचिवैः सह, अभिषेकाय रामस्य शत्रुघ्नः सचिवैः सह। पुरोहिताय श्रेष्ठाय सुहृद्भ्यश्चान्यवेदयत्, पुरोहिताय श्रेष्ठाय सुहृद्भ्यश्चान्यवेदयत्। ततस्तैर्वानरश्रेष्ठैरानीतं प्रेक्षतज्जलम् अभिषेकाय रामस्य शत्रुघ्नः सचिवैः सह। पुरोहिताय श्रेष्ठाय सुहृद्भ्यश्चान्यवेदयत्। ततः स प्रयतो वृद्धो, ततः स प्रयतो वृद्धो वसिष्ठो ब्राह्मणैः सह, वसिष्ठो ब्राह्मणैः सह रामं रत्नमये पीठे, रामं रत्नमये पीठे सहसीतं न्यवेशयत्, सहसीतं न्यवेशयत्। ततः स प्रयतो वृद्धो वसिष्ठो ब्राह्मणैः सह, ततः स प्रयतो वृद्धो वसिष्ठो ब्राह्मणैः सह रामं रत्नमये पीठे सहसीतं न्यवेशयत्, रामं रत्नमये पीठे सहसीतं न्यवेशयत्। ततः स प्रयतो वृद्धो वसिष्ठो ब्राह्मणैः सह रामं रत्नमये पीठे सह सीतं न्यवेशयत्।